अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रधानमन्त्रिणा नरेन्द्र मोदिना समं कृतवान् संवादम्। प्रधानमन्त्री मोदी मेड इन इंडिया इत्येतेषु उत्पादेषु वाणिज्यकर प्रवर्तननियमे अपचितेः कृतवान् घोषणाम्। स्वागतम्। भारत संयुक्त राज्य अमेरिका देशयोः सम्बन्धेषु समागतस्य स्वीकारात्मक परिवर्तनस्य सर्वैः अपि कृतं स्वागतम्। गृहमन्त्री अमित शाहः, रक्षामन्त्री राजनाथ सिंहः अथ विभिन्नाः केन्द्रीयमन्त्रिणः नेतारः च निर्णयं प्रतिपादितवन्तः ऐतिहासिकम्। संसदः द्वयोः सदनयोः प्रवर्तिता स्यात् राष्ट्रपतेः अभिभाषणमभिलक्ष्य धन्यवाद प्रस्तावे चर्चा। विभिन्नाः सांसदाः भवेयुः चर्चायां सम्मिलिताः। रशिया यूक्रेन संयुक्त राज्य अमेरिका मध्ये नवा त्रिपक्षीया वार्ता फेब्रुवरी मासस्य 4-5 दिनाङ्कयोः अबुधाबी इत्यत्र भविष्यति। रशिया यूक्रेन संघर्षस्य रोधनाय प्रवर्तयिष्यमाणायाः वार्तायाः प्राक् रशिया देशेन कीव स्थलम् आलक्ष्य कृतम् आक्रमणम्। बैडमिंटन एशिया टीम चैंपियनशिप इत्येतस्याः प्रतियोगितायाः अद्य प्रभृति भवेत् समारम्भः। प्रतियोगितायां स्थानसुनिश्चयनार्थं प्रयत्नः भविष्यति भारतीय पुरुषदलस्य। तत्रैव पीवी सिन्धु इत्येतस्याः अनुपस्थित्यां महिलादलस्य सामुख्यं प्रतियोगिताजयस्य भविष्यति समाह्वानपरः प्रयासः। साम्प्रतं वार्ताः विस्तरेण। संयुक्तराज्य अमेरिका देशेन भारताय वाणिज्यकर प्रवर्तननियमेषु अपचितेः घोषणा कृता। एतेन समं साम्प्रतं 25% मितात् अल्पमिता भूत्वा 18% मितः एव वाणिज्यकरः प्रवर्तयिष्यते। एतस्मिन् विषये संयुक्तराज्य अमेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रधानमन्त्रिणा नरेन्द्र मोदिना समं दूरभाषिकं संवादं कृतवान्। एतस्मिन् संवादविषये प्रधानमन्त्री नरेन्द्र मोदी एक्स इत्यत्र सूचितवान्। एतस्मै अद्भुतघोषणायै भारतस्य 1.4 अर्बुदजनपक्षतः राष्ट्रपतये ट्रम्प इत्येतस्मै प्रधानमन्त्री मोदी धन्यवादं प्रकाशितवान्। प्रधानमन्त्री मोदी लिखितवान् यत् यदा बृहत्तमार्थव्यवस्थाः अथ जगतः बृहत्तमलोकतन्त्राणि सम्मिल्य कार्यं कुर्वन्ति तदा कार्याणां लाभम् अस्माकं जनता प्राप्नोति। पारस्परिकरूपेण लाभप्रदाय सहयोगाय अपारावसराः अपि उद्घटिताः भवन्ति। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रधानमन्त्रिणा नरेन्द्र मोदिना इत्येतेन समं संवादं कृतवान्। ततः परम् असौ भारतम् अभिलक्ष्य प्रवर्तितस्य करनियमस्य अपचितेः घोषणां कृतवान्। एतस्मिन् विषये अनेके मन्त्रिणः स्वीयाः प्रतिक्रियाः प्रकाशितवन्तः। केन्द्रीय गृहमन्त्री अमित शाहः स्वीयां प्रतिक्रियां प्रकाशयन् स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् भारत संयुक्त राज्य अमेरिका देशयोः सम्बन्धान् उद्दिश्य दिनमिदं बृहत्तमम् अस्ति। यतोहि वाणिज्यगतः सन्धिः 18% मितात् अधिकाल्पकरनियमेन समं सिद्धा जाता, येन सुदृढव्यापारसम्बन्धस्य अथ मिथः विकासमार्गः इतः अपि अधिकं स्पष्टः भविष्यति। अहम् एतम् ऐतिहासिकं सन्धिम् अभिलक्ष्य प्रधानमन्त्रिणे नरेन्द्र मोदिने अथ राष्ट्रपतये डोनाल्ड ट्रम्प इत्येतस्मै वर्धापनानि प्रकाशयामि।
संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः प्रधानमन्त्रिणा नरेन्द्र मोदी इत्येतेन समं संवादं कृतवान्। ततः परम् असौ भारतम् अभिलक्ष्य प्रवर्तितस्य करनियमस्य अपचितेः घोषणां कृतवान्। एतस्मिन् विषये अनेके मन्त्रिणः स्वीयाः प्रतिक्रियाः प्रकाशितवन्तः। केन्द्रीय गृहमन्त्री अमित शाहः स्वीयां प्रतिक्रियां प्रकाशयन् स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् भारत संयुक्तराज्य अमेरिकादेशयोः सम्बन्धान् उद्दिश्य दिनमिदं बृहत्तमम् अस्ति, यतोहि वाणिज्यगतः सन्धिः 18% मितात् अधिकाल्पकरनियमेन समं सिद्धा जाता, येन सुदृढव्यापारसम्बन्धस्य अथ मिथः विकासमार्गः इतः अपि अधिकं स्पष्टः भविष्यति। अहम् एतम् ऐतिहासिकं सन्धिम् अभिलक्ष्य प्रधानमन्त्रिणे नरेन्द्र मोदिने अथ राष्ट्रपतये डोनाल्ड ट्रम्प इत्येतस्मै वर्धापनानि प्रकाशयामि। तत्रैव संयुक्तराज्य अमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येतस्य भारते करापचितेः घोषणाविषये स्वीयां प्रतिक्रियां प्रकाशयन् केन्द्रीय रेलमन्त्री अश्विनी वैष्णवः स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् संयुक्तराज्य अमेरिका भारतम् इति देशद्वयं जगतः बृहत्तमलोकतान्त्रिकदेशत्वेन अस्ति। राष्ट्रद्वयं स्वाभाविकसहयोगित्वेन अपि अस्ति। भारत संयुक्तराज्य अमेरिकादेशयोः समीपं शान्तिविकासपरकेभ्यः कार्येभ्यः अनेकाः सम्भावनाः सन्ति। द्वयोः देशयोः क्षमताः परस्परं सम्पूरयन्ति। उभौ अपि देशौ सम्मिल्य अत्याधुनिकप्रविधीनां विकासं कर्तुं शक्नुवन्ति अथ तादृशानां समस्यानां समाधानं कर्तुं समर्थाः सन्ति येन सकलः अपि संसारः लाभान्वितः स्यात्। भारत संयुक्तराज्य अमेरिकादेशयोः मध्ये प्रवर्तमानः व्यापारसन्धिः द्वयोः देशयोः भविष्यम् इतोपि अधिकं सुदृढं करिष्यति। संसदः उभयोः सदनयोः राष्ट्रपतिवर्यायाः अभिभाषणे चर्चा अद्यापि अनुवर्तिता भवेत्। लोकसभायां राष्ट्रपतिपदासीनायाः अभिभाषणे 18 होरावधिकी चर्चा निर्धारिता अस्ति। अपरत्र राज्यसभायाम् एतदर्थं 16 होरात्मकः अवधिः संकल्पितः अस्ति। सोमवासरे लोकसभायां तदा कोलाहलः जातः यदा नेतृप्रतिपक्षः राहुल गान्धी इत्यसौ प्राक्तनस्य स्थलसेनाध्यक्षस्य जनरल नरवणे इत्येतस्य पुस्तकस्य उल्लेखं कृतवान् यत् कदापि प्रकाशितं न गतम्। लोकसभाध्यक्षः राहुल गान्धी इत्येतं वारं वारम् अवरुद्धवान्, परम् असौ तत् पुस्तकाधृतां चर्चां कर्तुं प्रायतत। परिणामस्वरूपेण सदनस्य कार्याचरणं स्थगितं कृतम् आसीत्। लोकसभाध्यक्षेण राहुल गान्धी इत्येतस्य एते शब्दाः कार्याचरणपञ्जिकातः अपसारिताः सन्ति। इदं च अनुमीयमानमस्ति यत् अद्य लोकसभायां राष्ट्रपतिवर्यायाः अभिभाषणे चर्चा गतिरोधेन विना जायेत। अवधातव्ययोग्यमस्ति यत् 18 होराः यावत् चर्चायाः अनन्तरं बुधवासरे प्रधानमन्त्री राष्ट्रपतिवर्यायाः अभिभाषणे स्ववक्तव्यं प्रकाशयितुं शक्नुयात्। दिल्ल्यां मुख्यमन्त्रीपदासीना रेखा गुप्ता इत्यसौ सामान्यस्य अर्थसङ्कल्पपत्रस्य प्रशंसनम् अकरोत्। असौ अवदत् यत् एतत् अर्थसङ्कल्पपत्रं प्रत्येकमपि क्षेत्रं वृत्यवसरैः संयोजयति अथ भविष्यार्थमपि एतत् महत्त्वपूर्णं स्यात्। मुख्यमन्त्रीवर्या उक्तवती यत् अर्थसङ्कल्पपत्रे दिल्लीप्रदेशार्थं 13,500 कोटिरूप्यकाणाम् आवण्टनार्थं प्रधानमन्त्रिणं वित्तमन्त्रिपदासीनां च प्रति धन्यवादं वितनोमि। बजट में जो हमें दिल्ली के लिए एलोकेशन मिला, जो 1348 करोड़ रुपए, उसके लिए भी मैं धन्यवाद देना चाहती हूँ। शासकी के अंतर्गत जो 3 राज्य दिल्ली, पुडुचेरी और जम्मू एंड कश्मीर, इसके लिए पहले बजट हुआ करता था 6,275 करोड़ रुपए, अब उसको बढ़ा के 15,380 करोड़ कर दिया गया है। अर्थसङ्कल्पपत्रे दिल्ली मुख्यमन्त्रिपदासीनायाः वक्तव्यम् एतत् अर्थसङ्कल्पपत्रं सर्वेषां विश्वासं विजित्य सहयोगं कुर्यात्। अर्थव्यवस्थाम् अग्रेसारकम् अर्थसङ्कल्पपत्रमस्ति एतत्।
ऐषमः अर्थसङ्कल्पपत्रे प्रशासनेन संस्कृतिपुरातत्त्वादीनां विकासः महत्त्वपूर्णस्तम्भत्वेन प्रस्तुतः। एतस्मिन् सन्दर्भे संस्कृतिमन्त्रालयीयः सचिवः विवेकः अग्रवालः संसूचितवान् यत् संस्कृतिपुरातत्त्वविभागस्य अन्तर्गतं 15 संख्याकानि प्रमुखानि पुरातात्त्विकरिक्तस्थलानि संस्कृतिपर्यटनकेन्द्रत्वेन विकसितुं कर्तुं प्रस्तावः उपस्थापितं गतः इति। संस्कृति मंत्रालय के लिए बहुत महत्वपूर्ण बजट है, क्योंकि इस बजट में माननीय फाइनेंस मिनिस्टर ने ये डिक्लेयर किया है कि जो हमारी ASI की आर्कियोलॉजिकल साइट्स हैं, खासकर जो एक्सकेवेशन साइट्स हैं, उनकी डेवलपमेंट के लिए 15 ऐसी साइट्स को पूरी तरह से डेवलप करने के लिए फंड्स उपलब्ध किए जाएंगे। और डेवलपमेंट का मतलब ये है कि ये वैसी साइट्स हैं जहाँ पे अभी एक बार एक्सकेवेशन होने के बाद कोई विजिटर एक्सपीरियंस नहीं है, तो वहाँ पे पूरा कंप्लीट विजिटर एक्सपीरियंस क्रिएट करने के लिए उन साइट्स को पुनः एक्सकवेट करके उनके ऊपर व्यूइंग ब्रिजेस बना के, कैनपी बना के, इंटरप्रिटेशन सेंटर बना के उन साइट्स को ओपन किया जाएगा। और जो ये साइट्स ओपन होंगी उसमें ना केवल बहुत सारे विजिटर्स को सुविधा मिलेगी, बल्कि बहुत सारे जॉब्स क्रिएट होंगे। सममेव विवेकः अग्रवालः इतोपि विज्ञापितवान् यत् प्रशासनस्य उद्देश्यं केवलम् एतेषाम् ऐतिहासिकस्थलानां संरक्षणमात्रं नास्ति, अपि तु आधुनिकसुविधायुतानि कृत्वा एतानि ऐतिहासिकस्थलानि पर्यटनार्थम् आकर्षकाणि कारणायानि इति। अनेन स्थानीयसंस्कृतिः समेधिता स्यात्, क्षेत्रीयार्थव्यवस्था सुदृढा भवेत् अथ नूतनवृत्त्यवसराः सृष्टाः भवेयुः। तिब्बत क्षेत्रवास्तव्य आध्यात्मिक गुरुः दलाई लामा इत्यसौ लॉस एंजलिस इत्याख्ये नगरे आयोजिते 68तमे वार्षिके ग्रैमी पुरस्कार वर्गे स्वकं प्रथमं ग्रैमी इत्याख्यं ख्यातिप्राप्तं पुरस्कारं विजितवान्। असौ श्रेष्ठायां श्रव्याङ्कन सूत्रधार कथावाचन श्रेण्यां स्वस्मै मेडिटेशंस द रिफ्लेक्शंस ऑफ हिज होलिनेस द दलाई लामा इत्येतस्मै संगीतसंग्रहाय एतं प्रतिष्ठितं पुरस्कारं प्राप्तवान्। एतस्मिन् संगीतसंग्रहे करुणायाः शान्तेश्च सन्देशः अन्तर्निहितः अस्ति। एतेन साकमेव तत्र प्रसिद्धेन वादकेन अमजद अली खान इत्येतेन अथ तस्य पुत्राभ्यां रचितं मनोमोदकरं सङ्गीतं समाविष्टमस्ति इत्यपि अस्ति अवधानविशेषः। विश्वार्द्रभूमि दिवसावसरे ह्यः गोवाराज्यस्य कारापुर इत्यत्र आर्द्रभूमिसंरक्षणार्थं जागरूकता कार्यक्रमस्य आयोजनम् अभवत्। एतस्य हि कार्यक्रमस्य उद्घाटनं मुख्यमन्त्री प्रमोद सावन्तः कृतवान्। कार्यक्रमे विद्यालयीय छात्रान् समेत्य पर्यावरणसंरक्षणार्थं विशिष्टकार्यं समाचरद्भिः जनैः अपि सहभागः कृतः। मुख्यमन्त्री प्रमोद सावन्तः कार्यक्रमावधौ आर्द्रभूमिपरं महत्त्वं ख्यापितवान् अथ तत्संरक्षणार्थं विशेषम् आह्वानं कृतवान्। क्रीडावार्तायां बैडमिंटन एशिया टीम चैंपियनशिप इत्येषा प्रतियोगिता अद्य प्रभृति चीन देशे समारभेत। प्रसिद्ध क्रीडायाः PV सिन्धु इत्येतस्याः अनुपस्थितौ भारतीय महिलादलस्य समक्षं विजयश्रियम् अर्जनार्थं समाह्वानं भवेत्। भारतेन विगतसत्रे मलेशिया इत्यत्र स्वकं प्रथमं महिलादलगतं स्वर्णपदकं विजित्य इतिहासः रचितः आसीत्। सिन्धु इत्येतस्याः अनुपस्थितौ भारतीयस्य विजयाभियानस्य दायित्वं तन्वी शर्मा उन्नति हुड्डा इत्यनयोः युवक्रीडकयोः भवेत्। पंजाब राज्यस्य 17 वर्षीया तन्वी 24-2000 वर्षे चैंपियन टीम इत्येतस्मिन् दले सम्मिलिता आसीत्, परं तदा कस्यामपि स्पर्धायां सहभागं कर्तुम् असौ अवसरं न प्राप्नोत्। तत्रैव उन्नति हुड्डा इत्यसौ अपि 25-2000 वर्षस्य सफलसत्रस्य अनन्तरम् एतस्यां प्रतियोगितायां स्पर्धेत इति। एतेन सहैव वार्ता संस्करणम् एतत् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।